नमो नमः। मम नाम देवकीशिखा। अहं केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्रीसदाशिवपरिसरस्य शिक्षाशास्त्री द्वितीयवर्षीया छात्रा अस्मि। अधुना अहं पाठ्यचर्या इत्यमुं विषयम् आधारीकृत्य किञ्चित् वदामि। प्राचीनकालात् आरभ्य अधुना पर्यन्तं पाठ्यचर्यायाः आधारेण शिक्षा प्रदीयते। पाठ्यचर्या शिक्षायाम् उद्देशानां प्राप्तये साधनं वर्तते। यदि पाठ्यचर्या न भवेत् तर्हि शिक्षायाम् उद्देशानां प्राप्तिः न भवति। पाठ्यचर्या धुरीरूपेण शिक्षायां प्रचल्यते। पाठ्यचर्या इत्ययम् आङ्ग्लपदं करिकुलम् इति वर्तते। करिकुलम् इति शब्दः लेटिन् भाषायाः क्यूरेट् शब्दात् निष्पन्नो भवति, यस्य अर्थः धावनक्षेत्रम्। आङ्ग्लभाषायां रेस् कोर्स् इति वदामः। छात्राः स्वकीयं लक्ष्यं प्राप्तुं धावति। पाठ्यचर्यायाः ते समस्त अनुभवाः सम्मिलिताः भवन्ति, यान् बालकः स्वविद्यालयनिर्देशनेन प्राप्नोति। इयं पाठ्यचर्या अनियोजितम् अनेकाङ्गी च भवति। विद्यालये जायमानं सम्पूर्णक्रियाकलापानां समूहः भवति पाठ्यचर्या। पाठ्यचर्यायाः अर्थः। पाठ्यचर्यायाः त्रिधा अर्थः वर्तते, यथा शाब्दिकार्थः, संकुचितार्थः, व्यापकार्थश्च। पाठ्यचर्यायाः शाब्दिकार्थः यदि पश्यामः तर्हि पाठ्ययुक्तचर्या। पाठ्य नाम पठितुं योग्यं, पाठयितुं योग्यं वा। विषयवस्तुनः विषयसामग्री तथा चर्या इत्यस्य तात्पर्यं भवति नियमपूर्वकम् अनुसरणम्, अध्ययनम्, अध्यापनम्। अर्थात् पठितुं योग्यं विषयवस्तुनः नियमपूर्वकम् अनुसरणम्, अध्ययनम्, अध्यापनं च। पाठ्यचर्यायाः संकुचितार्थः यदि पश्यामः तर्हि पुस्तकीयज्ञानप्रदानस्य व्याख्यामात्रम्। अनन्तरं पाठ्यचर्यायाः व्यापकार्थः। पाठ्यचर्यायाः व्यापकार्थः यदि पश्यामः तर्हि इत्यस्य तात्पर्यं भवति ताभिः क्रियाभिः, क्रियाकलापैः च ये कक्षायाः अन्तः तथा कक्षायाः बहिः समायोजिता भवन्ति। पाठ्यचर्या अर्थानन्तरं पाठ्यचर्यायाः परिभाषा। कनिंघम महोदय मतानुसारं पाठ्यचर्या कलाकारस्य नाम शिक्षकस्य हस्ते विद्यमानम् एकम् उपकरणम् अस्ति। तामेव सामग्री नाम छात्रं स्वकीय आशयानुगुणं कलाभवने नाम विद्यालये परिवर्तिष्यति इति। क्रो एन् क्रो महोदय मतानुसारं शिक्षार्थिनः सर्वे अनुभवाः पाठ्यचर्यायां निहिताः वर्तन्ते, यान् शिक्षार्थिनः विद्यालयात् बहिः विद्यालये च प्राप्नोति। सर्वे च एते अनुभवाः कार्यक्रमे एकस्मिन् निबध्यन्ते चेत् छात्रस्य शारीरिक, मानसिक, संवेगात्मक, नैतिक, आध्यात्मिक च आदि विकासे संयोगं करिष्यति इति। पाठ्यचर्यायाः परिभाषा अनन्तरं पाठ्यचर्यायाः महत्त्वं। पाठ्यचर्यायाः अन्तर्गतं सम्मिलितं क्रियमाणं ज्ञानस्वरूपं विस्तरणं च सम्बद्धं समाजस्य शैक्षिक उद्देशानाम् उपरि निर्भरयते। अत एव देशकालपरिस्थिति अनुगुणं पाठ्यचर्यायां भिन्नता भवति। सामान्यतया पाठ्यचर्या सर्वाङ्गीणविकासस्य आधारः शैक्षिकव्यवस्था समायोजनी भवति। औपचारिक अनौपचारिक अनुभवानां सन्तुलनं छात्रजीवनहेतोः समग्रतायाः निर्धारणं, छात्रेषु स्वतन्त्रता, मौलिकता, सृजनशीलता इत्यादीन् गुणानां विकासः पाठ्यचर्यामाध्यमेन क्रियते। अतः पाठ्यचर्यायाः महत्त्वं पञ्चसु आधारेषु भवति, यथा शिक्षकाणां महत्त्वं,
छात्राणां महत्त्वं, सामाजिकमहत्त्वं, सांस्कृतिक उन्नयनां महत्त्वम् एवं च अवबोधविकासाय महत्त्वम्। पाठ्यचर्याप्रकाराः। पाठ्यचर्यायाः विविधाः प्रकाराः सन्ति। तेषु बाह्यपाठ्यचर्या, आन्तरिकपाठ्यचर्या, सामाजिकपाठ्यचर्या, शून्यपाठ्यचर्या इति अन्यतमः। बाह्यपाठ्यचर्या पाठ्यक्रमस्य तथा अन्यशैक्षिकगतिविधीनां बाह्यसंस्थाद्वारा यदा निर्धारणं क्रियते तद्भवति बाह्यपाठ्यचर्या। एतस्याः पाठ्यचर्यायाः क्रियान्वयनाय निर्देशानां रूपरेखाणां चापि निर्धारणं बाह्यसंस्थाद्वारा लिखितरूपेण क्रियते। अनन्तरम् आन्तरिकपाठ्यचर्या अध्यापकसमूहेन विद्यार्थीसमूहेन च संयुक्तरूपेण निर्धारितपाठ्यचर्या आन्तरिकपाठ्यचर्या इति। तस्यां पाठ्यचर्यायां शैक्षिक उद्देशानां पूर्तये शिक्षकछात्रसमूहेन विविधप्रकारकक्रियाणां पाठ्यक्रमस्य विषयाणां विषयवस्तूनाम् अन्यशैक्षिकगतिविधीनां च निर्धारणं क्रियते। अनन्तरं भवति सामाजिकपाठ्यचर्या। सामाजिक आर्थिकदृष्ट्या विद्यार्थिनाम् अनुभवानां विकासाय या पाठ्यचर्या निर्मीयते सा भवति सामाजिकपाठ्यचर्या। अत्र सामाजिक आवश्यकतानां पूर्तये वस्तुनिष्ठरीत्या विषयवस्तूनां क्रियाविधीनां च चयनं भवति, यथा कौशल आधारितप्रशिक्षणाय पाठ्यचर्या। अन्तिमं भवति शून्यपाठ्यचर्या। अनिर्धारितपाठ्यचर्या अथवा पूर्णतः अनिर्धारितपाठ्यचर्या भवति शून्यपाठ्यचर्या। पाठ्यचर्यानिर्माणस्य केचन सिद्धान्ताः अपि सन्ति, यथा जीवनसम्बन्धसिद्धान्तः, शैक्षिक उद्देशानुरूपितासिद्धान्तः, आदर्शव्यवहारप्रतिरूपसिद्धान्तः, उपयोगितायाः सिद्धान्तः, बालकेन्द्रितसिद्धान्तः, सृजनात्मकतायाः सिद्धान्तः, कार्यक्रीडासिद्धान्तः, संस्कृतिसभ्यतायाः च ज्ञानसिद्धान्तः, विविधतायाः नम्यतायाः च सिद्धान्तः, अग्रेदर्शितायाः सिद्धान्तः, अनुभवपूर्णतायाः सिद्धान्तः, मूल्य आदर्शप्राप्तिः सिद्धान्तः, सामुदायिकजीवनसम्बन्धिसिद्धान्तः, अवकाशाय प्रशिक्षणसिद्धान्तः, प्रजातन्त्रीयभावनायाः विकाससिद्धान्तः, प्रथापरम्परासिद्धान्तः, आवश्यकतायाः सिद्धान्तः, सहसम्बद्धतायाः सिद्धान्तः, विकासस्य सततप्रक्रियायां सिद्धान्तः, शिक्षाजीवन अवस्थानं सिद्धान्तः, वैयक्तिकभिन्नतायाः सिद्धान्तः, समानतायाः सिद्धान्तः, नवीनज्ञान अन्वेषणस्य सिद्धान्तः, क्रिया अनुभवयोः सिद्धान्तः इत्येव उक्त्वा विरमामि विस्तरात्। धन्यवादः।